अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्मविद्या प्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्मविद्या प्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्मविद्या प्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्मविद्या प्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्मविद्या प्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्मविद्या प्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्।
गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्
त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः
अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनम् हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनम् हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनम् हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनम् हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनम् हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनम् हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनम् हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्
गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रबोधश्च तस्मान्नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रबोधश्च तस्मान्नित्यं पठेन्नरः।